दक्षिणे कालिकेति। काली काली महाकाली कालिके पापनाशिनी धर्मार्थ मोक्षदे देवी नारायणी नमस्तुते। ऊर्ध्वे वामे कृपाणं करकमलकले छिन्नमुण्डं तथाधः सव्ये चाभिर्वरं च त्रिजगदघहरे दक्षिणे कालिकेति। जप्तैतन्नाम जेवा तव मनुविभवं भावयन्त्येतदम्ब तेषामष्टौ करस्था प्रकटितवदने सिद्धयस्त्र्यम्बकस्य वर्गाद्दं बह्नियुक्तं विधुरतिबलितं तत्रयं कूर्चयुग्मं लज्जाद्दण्डं च पश्चात्।